सजाता अनुविधुमानंदस्य गुणसखायोनो सगुणहरधुमादिपुत्राणि सदागा मानो निजः सदमन्यो दृष्टजुष तस्य मनः काडयुधोस्मान् वंगसेनावतो प्रस्तु युग्मयासंविदाजयतीरतस्नातस्वाय नैर्यज्ञः पुरयेषु सोमानन्दिरसेना जयन्तिमां नामवतो यदस्त्वग्रमायुष्य षोडश्य राज्यादित्यानां मृगाः महामंसम्भूर्णहर्षमा चावानां घोषो देवानां यतं मोदस्तादहो दर्शन्यं ध्वन्यव्यायुधाय युगसतानां महारामनायुषि गुंसे ओमुदयज्ञहवादिनानां येताम्यन्दो घोषाः अस्माकमिन्द्रः सप्रीतेषु द्विष्वास्माकं या ईश्वरः वस्ताः यजन्तः अस्माको वीराः उत्तरे भवामः त्वामः देवाः अवताहवेषु मीशां नित्यं पत्रोयन्ति मञ्जनागान यस्ते बलैः निर्दसृष्टिसुमैः तरन्धेनाहं प्राश्य तमसां संजन्ताम अवसृष्टाः प्रापत श्रद्धे ब्रह्मासमुन्नसृते दशाहं तस्याप्रत्यस्व आमामीशां तं चनोक्षिवः वेदायेदानन्दरुद्रो सम्यक्तो ग्रावः सन्तो बाहुनागृढयाः यथा सत तथयासेनाः अन्तः हरिषामाभ्येतीन ओदिशाः स्वर्गमाना तां हृदतमसां वक्रतेन यथा नियन्योन्यं तुम्हारी वासिका नरतिः सर्वयक्षितो नमन्ते गुरुनाथाम्यामि तत्त्वामराज्ञाहं प्रेतेनानो आस्तामरुरगिवरस्ते किन्तु त्वामहं देवामगन्तवति ओम जजमान शत्रुकामना संतकामः ओम हर हर महादेव ओम नमः शिवाय ओम नमः शिवाय हरि ओम विभ्रांगा बृहद्रत्या बृहद्योतिर् महावज्रानुर सत्यातः यज्ञ बतावहिता महावातः जुतो अभिरक्षति मनाहं